अथ चतुर्थोऽध्यायः। ओं कालाभ्रावां गणाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ओं ऋषिर्वाच शक्रादयसुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टो परिणिर्ति नम्रशिरोधरां सा वाग्विप्रहर्षपुलकोद्गमचारुदेहाः। देव्या यया तदमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्मभि दधातु शुभानि सानः। यस्या प्रभावमधुरं भगवाननन्दो ब्रह्माहरश्च न हि वक्तुमलं बलञ्च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सदां कुलजनप्रभवस्य रज्जा तां त्वां नदास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चादिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु। हेतु समस्तजगदां त्रिगुणाभिदोषैः न ज्ञायसे हरिहरादिभिरप्यपारां सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या। यस्या समस्तसुरदा समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमद एव जनैः स्वधा च। या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्यासि सा भगवती परमा हि देवी। शब्दात्मिका सुविमिलज्ञ जुषां निधानम् उद्गीतरम्यपदपाठवतां च साम्ना देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री। मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभव सागरनौरसङ्गा श्रीकटकैटभारिहृदैककृताधिवासा गौरी त्वमेव शशीबिमौलिकृतप्रतिष्ठा। ईशस्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् उद्यच्छ शाङ्गसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन् नीदं बलं सुविपुलं महिषासुरस्य। ते सम्मदा जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्या स एव निवृतात्मजभृत्यदारा येषां सदाभ्युदयता भवती प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्माणि अत्यादृतप्रतिदिनं सुकृतीकरोति स्वर्गं प्रयाति च ततो भवती प्रसादात् लोकत्रये विफलता ननु देवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि कातुधन्या सर्वोपकारकरणाय सदार्द्रजित्ता। एभिर्हदैर्जगदुपैति सुखं तथैदे कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी। दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानरिषु यत् प्रहिणोषि शस्त्रं लोकान् प्रयान्तुरिभवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी। खड्गप्रभानिकरविस्फुरणैस्ततोऽग्रैः
शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्य मतुल्यमन्यैः वीर्यं च हन्तृ हृदवेदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यदिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वयैव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीदादिवं रिपुगणाभयमप्यपास्तम् अस्माकमुन्मद सुरारिभवं नमस्ते। शूलेन पाहि नो देवी पाहि खड्गेन जाम्बिगे घण्टा स्वनेन न पाहि चापज्यानि स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तधेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मान् तदा भुवम् खड्गशूलगदादीनि यानि जास्त्रेणि दिम्बिगे करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगदां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैः दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणदान् सुरान्। देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतशत्रुः अस्माकं महिषासुरः यदि चापि वरो देयः त्वया अस्माकं महेश्वरी संस्मृता त्वं नो हिंसेदा परमापदः यश्च मर्त्यस्तवैरेभिः त्वां स्तोष्यत्यमलानने तस्य वित्तर्धि विभवैः धनदारादिभिः सम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेधा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैः जगदोऽर्थे तदात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रय निदैशिणी पुनश्च गौरी देहा सा समुद्भूता यथा भवत वधाय दुष्टदैत्यानां तदा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते। ह्रीं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णीयमन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिः नाम चतुर्थोऽध्यायः।